अथ करणार्पितस्थलम् आसञ्जनं समस्तानाम् आसञ्जनं समस्तानां करणानां परात्परे परे करणानाम् परात् परे शिवे यत्तदिदम् प्रोक्तम् शिवे यत्तदिदम् प्रोक्तम् कर्णार्पितमागमे कर्णार्पितमागमे यद्यत् कर्णमालम्ब्या यद्यत् कर्ण सुखम् भुङ्क्ते विषयजम् सुखम् तत्तच्छिवे समर्प्यैष तत्तच्छिवे समर्प्यैष करणार्पक उच्यते करणार्पक उच्यते अहङ्कारमदोद्रिक्तम् अहङ्कारमदोधृतम् अन्तःकरणवारणम् अन्तःकरणवारणम् वध्नीद्यः शिवालानि वध्नीद्यः शिवालाने, शिवालाने। सधीरः सर्वसिद्धिमान् सधीरः सर्वसिद्धिमान् इन्द्रियाणां समस्तानाम् इन्द्रियाणां समस्तानां मनः प्रथममुच्यते मनः प्रथममुच्यते वशीकृते शिवेतस्मिन् वशीकृते शिवेतस्मिन् किमन्यैस्तद्वशानुगैः किमन्यैस्तद्वशानुगैः इन्द्रियाणां वशीकारो इन्द्रियाणां वशीकारो निवृत्तिरिति गीयते निवृत्तिरिति गीयते लक्षीकृते शिवेशां लक्षीकृते शिवे तेषां कुतः संसारगाहनम् कुतः संसारगाहनम् संसारविषकान् संसारविषकान्तारा समुच्छेदकुठारिका समुच्छेदकुठारिका समुच्छेद कुठारिका उपशान्तिर्भवेत् पुंसा उपशान्तिर्भवेत् पुंसा इन्द्रियाणां वशीकृतौ इन्द्रियाणां वशीकृतौ इन्द्रियैरेव जायन्ते इन्द्रियैरेव जायन्ते पापानि सुकृतानि च पापानि सुकृतानि च तेषाम् समर्पणादिशे तेषाम् समर्पणादिशे कुतः कर्मणि बन्धनम् कुतः कर्मणि बन्धनम् प्रकाशमाने चितवन्हौ प्रकाशमाने चित्वन्हौ चित्वन बहिरन्तर्जगन्मये बहिरन्तर्जगन्मये समर्प्य विषयान् सर्वान् समर्प्य विषयान् सर्वान् मुक्तवज्जायते जनः यते जनः चित्तद्रव्यं समादाय चित्तद्रव्यं समादाय जगज्जातंः जगज्जातं महाहविः चिद्वन्हौ जुह्वतामन्तः चिद्वन्हौ जुह्वतामन्तः कुतः संसार विप्लवः कुतः संसार आत्मज्योतिषि चिद्रूपे आत्मज्योतिषि चिद्रूपे प्राणवायुनि धिते प्राणवायुनि बोधिते जुह्वं समस्त विषयान् जुह्वंसमस्त विषयान् तन्मयो भवति ध्रुवम् तन्मयो भवति ध्रुवम् इन्द्रियाणि समस्तानि इन्द्रियाणि समस्तानि शरीरं भोगसाधनम् शरीरं भोगसाधनम् शिवपूजाङ्ग भावेन शिवपूजाङ्ग भावेन भावयन्मुक्तिमाप्नुयात् भावयन्मुक्तिमाप्नुयात् इति करणार्पितस्थलम्